दीर्घायुत्वाय बृहतेरणाय रिष्यन्तो दक्षमाणाः सदैव मणिं विष्कन्धदूषाणं जङ्गिडं बिभ्रुमो वयम् जङ्गिडो जम्भाद्विष्कन्धादभिशोचानात् मणिः सहस्रवीर्यः परिणः पातु विश्वतः अयं विष्कन्धं सहतेयं बाधते अत्रिणाः अयन्नो विश्वभेषजो जङ्गिडः पात्वं हासः देवैर्दत्तेन मणिना जङ्गिडेन मयो भुवा विष्कन्धं सर्वारक्षांसि व्यायामे साहामहे शनश्च मा जङ्गिडश्च विष्कन्धादभिरक्षताम् अरण्यादन्य आभृतः कृष्य अन्यो रसेभ्यः कृत्यादूषीरयं मणिरथो अरातिदूषीः अथो सहस्वान् जङ्गिडः प्रणआयोंषितारिषत्